ससागरमनादृश्यमतिक्रम्य महाबलः त्रिकूटशिखरे लङ्कां स्थितां स्वस्थो ददर्शः। ततः पादवमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टस्थितस्तत्र बभो पुष्पमयो यथा। योजनानां शतं श्रीमान् तीर्त्वाप्युत्तमविक्रमः अनिश्वसन् कपिस्तत्र न ग्लानिमधिगच्छति। शतान्यहं योजनानां क्रमेयं स्वबहून्यपि किं पुनः सागरस्यान्तं सङ्ख्यातं शतयोजनम्। स तु वीर्यवतां श्रेष्ठः प्रवतामपि चोत्तमः जगाम वेगवान् लङ्कां लङ्घयित्वा महोदधिं। शाद्वलानि च नीलानि गन्धवन्ति वनानि च गण्डवन्ति च मध्येन जगाम नगवन्ति च। शैलांश्च तरुसञ्छन्नान् वनराजेश्च पुष्पिताः अभिचक्राम तेजस्वी हनुमान् प्लवगर्षभः। स तस्मिन्नचले तिष्ठन् वनान्युपवनानि च सननाग्रे च तां लङ्कां ददर्श पवनात्मजः। सरलान् कर्णिकारांश्च खर्जूरांश्च सुपुष्पितान् प्रियालून्मुचुलिन्दाश्च कुटजान् केतकानपि प्रियङ्गून् गन्धपूरांश्च नीपान् सप्तञ्छदास्तथा आसनान् कोविदारांश्च करवीरांश्च पुष्पितान् पुष्पभारनिबद्धांश्च तथा मुकुलितानपि पादपान् विहगाकीर्णान् पवनाधूतमस्तकान् हंसकारण्डवाकीर्णा वापि पद्मोत्पलायुताः आक्रीडान् विविधान् रम्यान् विविधांश्च जलाशयान् सन्ततान् विविधैर्वृक्षैः सर्वर्थफलपुष्पितैः उद्यानानि च रम्याणि ददर्श कविकुञ्जरः। समासाद्य च लक्ष्मीवान् लङ्कां रावणपालितां परिकाभिः सपद्माभिः सोत्पलाभिरलङ्कृतां सीतापहरणार्थेन रावणेन सुरक्षितां समन्ताद्विचरिद्भिश्च राक्षसैरुर्गतन्विभिः काञ्चनेनावृतां रम्यां प्राकारेण महापुरीं गृहश्च ग्रहसंकाशैः शारदाम्बुदसन्निभैः पाण्डुराभिप्रतोरीभिरुच्चाभिरभिसंवृताम् अट्टालकशताकीर्णां पताकाध्वजमालिनीं तोरणैकाञ्चनद्युर्वैर्लतापङ्क्तिविचित्रितैः ददर्श हनुमान् लङ्कां दिवि देवपुरीं यथा। गिरिमूर्ध्निं स्थितां लङ्कां पाण्डुरैर्भवनैशुभैः ददर्श सकपिश्रेष्ठः पुरमाकाशगं यथा। पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा प्लवमानमिवाकाशे ददर्श हनुमान् पुरीम्। वप्रप्राकारजघनां विपुलाम्बुनवाम्बरां शतघ्निशूलकेशान्तामट्टालकवतंसकां मनसेव कृतां लङ्कां निर्मितां विश्वकर्मणा द्वारमुत्तरमासाद्य चिन्तयामास वानरः। कैलासशिखरप्रख्यामालिकन्तीमिवाम्बरं दीयमानामिवाकाशमुच्छ्रितैर्भवनोत्तमैः सम्पूर्णां राक्षसैर्घोरैर्नागैर्भोगवतीमिव अचिन्त्यां सुकृतां स्पष्टां कुबेराध्युषितां पुरा दंष्टिभिर्बहुभिर्शूरैः शूलपट्टितपाणिभिः
रक्षसां राक्षसैर्घोरैर्गुहामाशी विषैरिव तस्यास्तमहितीं गुप्तिं सागरं च निरीक्षसः रावणं च रिपुं घोरं चिन्तयामास वानरः आगत्यापीह हरयो भविष्यन्ति निरर्थका न हि युद्धेन वै लङ्का शक्या जेतुं सुरैरपि इमां तु विषमां दुर्गां लङ्कां रावणपालितां प्राप्यापि स महाबाहो किं करिष्यति राघवः अवकाशो न सान्त्वस्य राक्षसेष्वभिगम्यते न दानश्च न भेदश्च नैव युद्धस्य दृश्यते चतुर्नामे विहिरतिर्वानराणां महात्मनां वालिपुत्रस्य नीलस्य मम राज्ञस्य धीमतः यावज्जानामि वैदेहीं यदि जीवति वानवा तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजां ततस्तचिन्तयामास मुहूर्तं कविकुञ्जरः गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदये रतः अनेन रूपेण मया न शक्या रक्षसां पुरी प्रवेष्टुं राक्षसैर्गुप्तः क्रूरैर्बलसमन्वितैः उग्रौजसो महावीर्यः बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गता लक्ष्येन रूपेण रात्रौ लङ्कापुरी मया प्रवेष्टुं प्राप्तकालं मे कृत्यं साधयितुं महत् तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां सुरासुरैः हनुमान् चिन्तयामास विनिश्चित्य मुहुर्मुहुः केनोपायेन पश्येयं मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत् कथं कार्यं रामस्य विदितात्मनः एकामेकस्य पश्येयं रहिते जनकात्मजाम् भूताश्चार्था विपद्यन्ते देशकालविरोधिताः विक्लवं दूतमासाद्य तमस्तूर्योदये यथा अर्थानर्थान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्ति हि कार्याणि दूताः पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न वृथा भवेत् मयि दृष्टे च रक्षोभिरामस्य विदितात्मनः भवेद्व्यर्थमिदं कार्यं रावणानर्थमिच्छतः न हि शक्यं क्वचित् स्थातुमविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुतान्येन केनचित् वायुरप्यत्र नाज्ञातश्चरेदिति मतिर्मम न ह्यश्च विदितं किञ्चिद् राक्षसानां बलीयसाम् इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशमुपयास्यामि भर्तुरस्थश्च हीयते तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः लङ्कामभिपतिष्यामि राघवस्यार्थसिद्धये रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदाम् विचिन्वन् भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति संचिन्त्य हनुमान् सूर्यशास्त्रमयं कपिः
ఆచకాంక్షే తదా వీరో వైదాహ్యదర్శనోత్సుకః సూర్యే చాస్తం గతే రాత్రౌ దేహం సంక్షిప్య మారుతి పృషదంశకమాత్రస్తన్ బభూవాద్భుతదర్శనః ప్రదోషకాలే హనుమాన్ స్తూర్ణముత్ప్లుత్య వీర్యవాన్ ప్రవివేశపురీం రమ్యాం సువిభక్తమహాపథాం ప్రాసాదమాలావితతాం స్తంభైకాంచనరాజతైః శాతకుంభమయైర్జాలైర్గంధర్వనగరోపమాం సప్తభౌమాష్టభౌమైశ్చ సదదర్శ మహాపురీం తరైస్ఫాటికసంకీర్ణైః ఏకాత్తస్వరవిభూషితైః వైడూర్యమణిచిత్రైశ్చ ముక్తాజాలవిభూషితైః తరైః శుశుభిరేతాని భవనాన్యత్ర రక్షసాం కాంచనాని చ చిత్రాని తోరణాని చ రక్షసాం లంకాముద్యోతయామాసుః సర్వతః అచింత్యామద్భుతాకారాం దృష్ట్వా లంకాం మహాకపిః ఆసీద్విషణ్ణో హృష్టశ్చ వైదేహ్యదర్శనోత్సుకः సపాండురావిద్ధ విమానమాలినీం మహార్గజాంబూనరజాలతోరణాం యశస్వినీం రావణబాహుపాలితాం చపాచరైర్భీమబలైః సమావృతాం చంద్రోऽపి సాచివ్యమివాస్య కుర్వన్ తారాగణైర్మధ్యగతో విరాజన్ జ్యోత్స్నావితానేన విచర్య లోకం ఉత్తిష్టతే నైకసహస్రరశ్మిః శంఖప్రభం క్షీరం మృణాళవర్ణం ఉద్గచ్చమానం వ్యవభాసమానం దదర్శ చంద్రం స హరిప్రవీరః పోప్లూయమానం సరసీవహంసం ఇత్యార్షే శ్రీమద్ రామాయణే వాల్మీకీయ ఆదికాయే సుందరకాండే ద్వితీయः సర్గः।